दशमस्कन्धः अथैकोनचत्वारिंशोऽध्यायः 39th chapter रागं कुन्दलवराळि श्रीशुक उवाच सुखोपविष्टः पर्यङ्के रामकृष्णोरुमानितः लेभे मनोरथान् सर्वान् पतियान् स चकारः किमलभ्यं भगवती प्रसन्ने श्रीनिकेतने तथापि तत्परा राजन् न हि वाञ्छन्ति किञ्चन सायन्तनाशनं कृत्वा भगवान् देवकीसुतः सुहृत्सुवृत्तं कंसस्य पप्रच्छ अन्यचिकीर्षितम् तात सौम्यागतः कच्चित् श्रीभगवानुवाच तात सौम्यागतः कच्चित् स्वागतं भद्रमस्तु वः अपि स्वज्ञातिबन्धूनाम् अननीवं मनामयं किं नु न कुशलं पृच्छेदमाने कुलामये कंसे मातुलनां यङ्ग स्वानाम्नः तत्प्रजासु च अहो अस्मदभूत्पूरी पित्रोः वृजिनमार्गयोः यद्धेतो पुत्रमरणं यद्धेतोर्बन्धनं तयोः इष्टाद्य दर्शनं स्वानाम किं सौम्यकाङ्क्षितं सञ्जातं मन्यतां तात तव आगमन कारणं श्रीशुकोवाच पृष्टो भगवता सर्वं वर्णयामास माधवः वैरानुबन्धं दृशो वसुदेववदोद्यमं यत्सन्देशो यदत्तं बाधो तत्सम्प्रेषितः स्वयं यदुक्तं नारदेनास्य सुजन्म आनकदुन्दुभेगे श्रुत्वा क्रूरवचः पृष्टः बलश्च परवीरः रहस्यनन्दं पितरं राज्ञादिष्टं विचक्रतुः गोपान् समादिशत्सोऽपि कृत्यतान् सर्वघोरजः उपायनापि गृह्णीतुं युज्यन्तां शकटानि च यास्यामश्वो मधुपुरीं दास्यामो नृपतेरसान् रक्ष्याम सुमहत्पर्व यान्ति जानपदा किल एवम् आघोषय क्षत्रानन्द गोपस्व गोकुले गोप्यस्ताः तं तदुपश्रुत्य बभूः व्यतिदाभृशं रामकृष्णौ पुरीं नेतुम् अक्रूरं व्रजमागतम् काश्चित् तत्प्रकृतः कृतापश्वासम्लानमुखश्रियः संसद्दुकूलवलया केशग्रन्थश्च काश्चन न्यासतत् अनुध्यान निवृत्ताशेषवृत्तयः नाभ्यजानन्निमं लोकम् आत्मलोकं गता इव स्मरन्तश्च अपराशौर्ये अनुरागस्मितेरिताः हृदि स्पृशः चित्रपदागिरः सम्मुमुहुः स्त्रियः कतिं सुललितां चेष्टां सिक्तहासावलोकनम् शोकापहानिर्माणि प्रोद्धामचरितानि च चिन्तयन्त्यो मुकुन्दस्य भीता विरङ्कातराः समेता सङ्घर्षः प्रोचुः अश्रुमुख्योच्युताशयाः गोप्य ऊचुः अहो विदातः तव न क्वचिद्दया संयोज्य मैत्र्या प्रणयेन देहिनः रागं मुखारि तांश्च अकृतार्थान् वियुनङ्क्ष्यपार्थकं विक्रीडितं ते अर्भकचेष्टितं यथा यस्त्वं प्रदर्श्यासितकुन्तलावृतं मुकुन्दवक्त्रं सुकपोलमुन्नसं शोकापनोदस्मितलेशसुन्दरं करोषि पारोक्ष्यं असाधु ते कृतं क्रूरस्त्वम् अक्रूरसमाख्यया स्मः चक्षुर्हि दत्तं हरसे पदाख्यवत् येनैकदेशे अखिल सर्गसौष्ठवं त्वदीयमद्राक्ष्मवयं मधुत्विषः ननन्दसूनुः क्षणभङ्गसौहृदः समीक्षतेन स्वकृतातुरावत विहाय गेहान् सुजनान् सुतान् पतीन् तद्दास्य मद्धोपगता नवप्रियः सुखं प्रभातारजनीयमाशिषः सत्या बभूवयोषितां ध्रुवम् या सम्प्रविष्टस्य मुखं व्रजस्पतेः पास्यन्ति अपाङ्गोत्कलितस्मितासवम् सा मुकुन्दो मधुमञ्जुभाषितैः गृहीतचित्तः परवान् मनस्यपि कथं पुनर्नः प्रतियास्यते बला ग्राम्यासलज्जस्मित विभ्रमैर्भ्रमन् अद्य ध्रुवं तत्र दिशो भविष्यते दाशार्ह भोजान्तकरिष्टि सात्वदा महोत्सव श्रीरमणं गुणास्पदं रक्ष्यन्ति ये चाध्वनि देवकी सुतं मयि तत्पिदस्या करुणस्य नाम भूत्
अक्रूर इत्येतद् अतीव दारुणः योऽसो अनाश्वास्य सुदुःखितं जनम् प्रियात् प्रियं नेष्यति मारमद्भारमध्वनः अनार्धतीरेश समास्थितो रथम् तमन्वमे चत्वरयन्ति दुर्मदाः गोपा अनोभिस्तविरैरुपेक्षितम् दैवं च नोद्यः प्रतिकूलमिहते निवारयामः समुपेत्य साधवम् किं नो करिष्यन् कुलवृद्धबान्धवाः मुकुन्दसङ्गादिविषार्धदुस्त्यजात् देवेन विध्वंसित दीनचेतसा यस्यानुरागललितस्मितवल्गुमन्त्रलीलावलोकपरिरम्भण रासगोष्ठ्या नीतास्मन क्षणमिव क्षणदा विनातम् गोप्य कथं नु अतितरेम तमो दुरन्तम् यो नक्षये व्रजमनन्त सकः परीतो गोपैर्विषकुररजश्चुलितालकस्सृक् वेणुं क्वणन् स्मितकटाक्षनिरीक्षणेन चित्तं छिनोत्यमुमृतेनु कथं भवेन् श्रीशुक उवाच रागं कुन्दलवराळि एवं ब्रुवानाविरहातुरावृशं व्रजस्त्रियः कृष्णविषक्तमानसाः विसृज्य लज्जा मृदुस्पसुस्परं गोविन्दा दामोदराय माधवेति स्त्रीणामेवं नुदन्तीनामुदिते सवितर्यत अक्रूरश्चोदयामास कृतमैत्रादिको रतं गोपास्तं मन्वसज्जन्तनन्दाद्याशकटैस्तदः आदायोपायनं पूरी कुम्भान् घोरससंभृतान् गोप्यश्च दयितं कृष्णं मनुवृज्यानुरञ्जिताः प्रत्यादेशं भगवतः काङ्क्षन्तिश्चावतस्तिरे तास्तदा दप्यतीर्वीक्ष्य सुप्रस्थाने यदुत्तमः सान्त्वयामास सप्रेमैः आयास्य इति दौत्यकैः यावदालक्ष्यते केतुः यावद्वेणुरेणुरतस्य च अनुप्रस्तावितात्मानो लेख्यानीवोपलक्षिताः ताः विलाशानिववृतुः गोविन्द विनिवर्तने विशोकाहनियुः गायन्तः प्रियचेष्टितं भगवानपि सम्प्राप्तो रामाक्रूरयुतो नृपरथेन वायुवेगेन कालिन्दीम् अघनाशिनीं तत्रोपस्पृश्य पानीयं पीत्वा मृष्टं मणिप्रभं वृक्षशण्डम् उपव्रज्य स रामो रथमाविशत् अक्रूरस्तु उपामन्त्र्य निवेशितरथो रथोपरि कालिन्द्या हदमागत्य स्नानं विधिवदाशरत् निमज्य तस्मिन् सलिले जपन् ब्रह्मसनातनं तावेव ददृशे क्रूरः रामकृष्णौ समन्वितौ तौ रथस्तु कथमिह सदौ आनगदुन्दुभेगे तर्हि स्मृत्युन्दने हस्त इत्युन्मज्य व्यचष्ट सः तत्रापि च यथा पूर्वम् आसीनो पुनरेव जः यमज्जद्दर्शनं यन्मे वृषा किं सलिले तयोः भूयस्तत्रापि सौद्राक्षीत स्तूयमानममी महीश्वरम् सिद्धचारणगन्धर्वैः सुरैः नतकन्धरैः सरस्रशिरसं देवं सहस्रपनमौलिनं नीलाम्बरं विसश्वेतं शृङ्गैः श्वेतमिव स्थितम् सप्तस्योत्सङ्गे घनश्यामं पीतकोशे अवाससं पुरुषं चतुर्भुजं शान्तं पद्मपत्रारुणेक्षणं चारुप्रसन्नवदनं चारुहासनिरीक्षणं सुभ्रूणसञ्चारुकर्णं सुकुपोलारुणाधरं प्रलम्बपेवरभुजं तुङ्गासोरस्थलश्रियं कम्बुकण्ठं निम्ननाभिं बलिमत्पल्लवोदरं कटितटश्रोणीकर भौरुद्वयान्वितं चारुजानुयुगं चारुजङ्गायुगलसंयुतम् तुङ्गगुल्पारुणनखव्रातदीप्तिभिर्वृतं नवाङ्गुल्यङ्गुष्ठदलैः विलसत्पादपङ्कजं सुमहार्घमणिव्रात किरीटकटकाङ्गदैः कटिसूत्रब्रह्मसूत्रहारणूपुरकुण्डलैः विराजमानं पत्तकरं शङ्खचक्रगदाधरं श्रीवत्सवक्षसम्भ्राजत्कौस्तुभं मनमालिनं सुनन्दनन्दः प्रमुखैः पार्षदैः सनकादिभिः सुरेशे ब्रह्मरुद्रादिः नवभिश्च द्विजोत्तमैः प्रह्लाद नारद वसुप्रमुखैः भागवतोत्तमैः स्तूयमानं पृथग्भावैः वचोभिः यमलात्मभिः श्रिया पुष्ट्या गिरा कान्त्या कीर्त्या दुष्ट्येलयोर्जया विद्यया शक्त्या माया च निषेवितम् विलोक्य सुभृशं प्रीतः भक्त्या
वरनयायितः शिष्यत्तनूरुहो भाव परिक्लिन्नात्मलोचनः गिरागत्कतया स्तुषीत् सत्त्वमालम्ब्य सात्वदहानम् प्रणम्य मूर्ध्ना वहितः कृताञ्जलिपुटः शनैः। इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां दशमस्कन्धे पूर्वार्धे अक्रूर प्रतियाने कोनचत्वारिंशोऽध्यायः। श्रीहरये नमः, श्रीहरये नमः, श्रीहरये नमः। गोपिका जीवनस्मरणं गोविन्दा गोविन्दा।